नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं चतुरशीतितमं दशकं समन्तपञ्चकयात्रावर्णनम्। क्वचिदर्थतपनोपरागकाले पुरिनिदधद्घृतवर्मकामसूनु यदुकुलमहिलावृतः सुतीर्थम् समुपगतोऽसि समन्तपञ्चकाख्यम्। बहुतरजनता हिताय तत्र त्वमपि पुनन्विनिमज्य तीर्थतोऽयम् द्विजगणपरिमुक्तवित्तराशिः सममिलथः कुरु पाण्डवादिमित्रैः। तव खलु दयिता जनैः समेता द्रुपदसुता त्वयि गाढभक्तिभारा तदुदित भवदाहृतिप्रकारैः अतिमुमुदे सममन्यभामिनीभिः। तदनु च भगवन्निरीक्ष्य गोपान् अतिकुतुकादुपगम्य मानयित्वा चिरतरविरहातुराङ्गरेखाः पशुपवधूः सरसन्त्वमन्वयासीः। सपदि च भवदीक्षणोत्सवेन प्रमुषितमानहृदान्वितम्बिनीनाम् अतिरसपरिमुक्तकञ्चुलीके परिचयहृद्यतरे कुचेऽन्यलर्षीः। रिपुजनकलहैः पुनः पुनर्मे समुपगतैर्यती विलम्बनाभूत् इति कृतपरिरम्भणे त्वयिद्राक् अतिविवशा खलु राधिका निलिल्ये। अपगतविरहव्यथास्तदाताः रहसि विधाय ददाथ तत्त्वबोधम् परमसुखचिदात्मकोऽहमात्मेत्युदयतु वः स्फुटमेव चेतसीति। सुखरसपरिमिश्रितो वियोगः किमपि पुरा भवदुद्धवोपदेशैः समभवदमुत्तः परन्तु तासां परमसुखैक्यमयी भवद्विचिन्ता। मुनिवरनिवहैस्तवाथ पित्रा दुरितशमाय शुभानि पृच्छमानैः त्वयि सति किमिदं शुभान्तरैरित्युरुहसितैरपि याजितस्तदासौ। सुमहति यजने वितायमाने प्रमुदितमित्रजने सहैव गोपाः यदुजनमहितास्त्रिमासमात्रं भवदनुषङ्गरसं पुरेव भेजुः। व्यपगमसमये समेत्य राधां दृढमुपगूह्य निरीक्ष्य वीतखेतां प्रमुदितहृदयः पुरं प्रयातः पवनपुरेश्वर पाहि माङ्गदेभ्यः। इति श्रीमन्नारायणीये समन्तपञ्चकयात्रावर्णनं नाम चतुरशीतितमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते।